अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। पश्चिमबंगालस्य राज्यपालः सीवी आनंद बोस इत्येषः अद्य हिंसा प्रभावितस्य मुर्शिदाबाद स्थलस्य कुर्यात् यात्राम्। गतदिने राज्यपालः मालदा स्थले मुर्शिदाबाद हिंसा पीडितानां दुःखम् अवगतवान्। अद्य विश्व लिवर इति यकृत दिवसः अस्ति। यकृत सम्बद्धानां रोगाणां विषये जागरूकीकरणं दिवसायोजनस्य उद्देश्यम्। अत्रान्तरे गृहमन्त्री अमितशाहः नवदिल्ल्याम् आयोज्यमानं कार्यक्रमं सम्बोधयेत्। रक्षामन्त्री राजनाथ सिंहः अद्य लखनऊ नगरे सांसद खेल महाकुम्भस्य कुर्यात् उद्घाटनम्। चतुर्दिनानि यावत् आयोज्यमानेषु खेलेषु 25,000 क्रीडकाः खेलप्रेमिणः च सहभागितां समाचरिष्यन्ति। राष्ट्रिय परीक्षाभिकरणेन जेईई इत्यनेन ऐषमः परिणामाः घोषिताः। 24 छात्राः 100% अंकान् प्राप्तवन्तः। छात्राः jeimain.nta.nic.in इत्येतस्मिन् वेबफलके परिणामान् द्रष्टुं शक्नुवन्ति। अन्ते तावत् ऋतुविभागेन हिमाचलप्रदेशे प्रचण्डवृष्टिपातस्य उपलवृष्टेः च सञ्चेतना प्रकाशिता। तत्रैव उत्तराखण्ड, गुजरात, दीव, दमन, दादरा, नगर हवेली इत्येतेभ्यः क्षेत्रेभ्यः 7 दिनानि यावत् भीषणोष्णप्रकोपपरा सञ्चेतना अपि प्रकाशितं गता। वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी टेस्ला निर्माण्याः सीईओ पदासीनेन एलन मस्क इत्यनेन संवादं साधितवान्। एतद्वृत्तं प्रधानमन्त्रिणा सामाजिकसञ्चारपटले एक्स इत्यत्र प्रकाशितवान्। एलन मस्क इत्यनेन संवादः जातः। विभिन्नप्रकरणेषु चर्चा अभवत्। यत्र एतद्वर्षारम्भे वाशिङ्ग्टन् डीसी इत्यत्र अस्माकम् उपवेशनकाले सम्मिलितविषयाः अपि आसन्। आवाभ्यां प्रौद्योगिकी नवाचारक्षेत्रेषु सहयोगाय अपारसम्भावनासु चर्चा कृता। भारतम् एषु क्षेत्रेषु संयुक्तराज्य अमेरिका इत्येतेन समं स्वसन्धिम् अग्रे संवर्धनाय प्रतिबद्धम् अस्ति। सूचना प्रसारण राज्यमंत्री डॉक्टर एल मुरुगन बहुप्रतीक्षितस्य विश्व ऑडियो विजुअल मनोरंजन शिखर सम्मेलनस्य वेव्स इत्याख्यस्य प्रवर्तमानसज्जतानां व्यापकसमीक्षां कृतवान्। मुर्शिदाबाद क्षेत्रे वक्फ अधिनियमं विरुध्य प्रदर्शनस्य पश्चात् प्रसृत हिंसाकाले राज्यपालः डॉक्टर सीवी आनंद बोस इत्येषः गतदिने मालदा क्षेत्रं प्राप्तवान्। तत्र असौ उक्तवान् यत् विधिव्यवस्थां विधातुं राज्यप्रशासनस्य दायित्वमस्ति। यदि राज्याय सहयोगः अपेक्षते चेत् वयं केन्द्रीयबलं प्रेषयितुं सन्नद्धाः। तत्रैव अद्य असौ मुर्शिदाबाद प्रान्तस्य प्रभावितक्षेत्रेषु गच्छेत्। अतः प्राक् मुख्यमन्त्रिपदासीनया ममता बैनर्जी इत्यनया राज्यपालः मुर्शिदाबाद यात्राम् अवरोद्धुं साग्रहं कथितः, यद्धि तेन न ध्यातम्। राजभवनस्य सूत्रानुसारम् अद्य राज्यपालः शमशेरगंज, धुलियान, सुत्ती, फरक्का क्षेत्राणां यात्रां कर्तुं शक्नोति। एतेषु क्षेत्रेषु सद्य एव वक्फ अधिनियमं विरुध्य विरोधप्रदर्शनकाले हिंसायां 3 जनाः दिवङ्गताः आसन्। राज्यपालस्य मृतकपरिजनैः मेलनस्यापि योजना अस्ति। मुर्शिदाबाद हिंसा प्रकरणस्य निरीक्षणं कर्तुं राज्यप्रशासनेन 20 सदस्यीयं विशेषनिरीक्षणदलस्य SIT संघटनं कृतम्। उच्चन्यायालयेन विस्थापितानां प्रत्यावर्तनाय समितिं विधातुं निर्देशाः ख्यापिताः सन्ति। प्रभावितक्षेत्रेषु च केन्द्रीयबलस्य योजनामपि सुनिश्चितम् अस्ति। Bring the situation back to normalcy earlier, and also to establish peace in society. I will listen to the grievances of those who are in the camps here, understand their sentiments, feelings, their needs,
then we'll take proactive action, redress our grievances at the earliest. Let me first go and share the experience of those who are in the camp, then I will give my comment later. रक्षामंत्री अथ लखनऊ नगरस्य सांसदः राजनाथसिंहः लखनऊ नगरं गतः अस्ति। अत्रान्तरे असौ लखनऊ नगरस्य केडी सिंह बाबू स्टेडियम इत्याख्ये प्राङ्गणे अद्य सांसद खेल महाकुम्भस्य शुभारम्भं कुर्यात्। अत्र खेलायोजने 25,000 अपि अधिकं प्रतिभागिनः सहभागितां करिष्यन्ति इति सम्भाव्यते। स्वदेशी खेलानां संवर्धनाय आयोज्यमाने एतस्य खेलायोजनस्य उद्घाटन समारोहे मुख्य अतिथीनां समक्षं कलरी पयट्टु योग मल्लखम्भ इत्येतेषां विशिष्ट खेलानामपि प्रदर्शनम् आयोजितं स्यात्। कार्यक्रमे राजनाथसिंहः उत्कृष्ट प्रदर्शनकर्तृभ्यः क्रीडकेभ्यः सम्मानमपि प्रदद्यात्। सममेव असौ नगरस्य विभिन्नक्षेत्राणां दलस्य कार्यकर्तृभिः प्रबुद्धजनैः अथ नागरिकैः समं संवादमपि कुर्यात्। तत्रैव रक्षामंत्री राजनाथसिंहः गतदिने छत्रपति संभाजीनगरे महाराणा प्रतापस्य प्रतिमाम् अनावृतवान्, तस्मै श्रद्धाञ्जलिं च समर्पितवान्। अत्रावसरे महाराष्ट्रराज्यस्य मुख्यमंत्री देवेन्द्र फडणवीस इत्येषः अपि महाराणा प्रतापवर्याय श्रद्धाञ्जलिम् अर्पितवान्। सममेव तत्र आयोजितं कार्यक्रमं सम्बोधयन् रक्षामंत्री सविशेषं कथितवान् यत् भारतं रक्षोत्पादक्षेत्रे आत्मनिर्भरं कर्तुं सजवं कार्यं समाचरति। भारत को डिफेंस प्रोडक्शन के मामले में भी सेल्फ रिलायंट बनाने के लिए हम लोग पूरी तरह से कमिटेड हैं। आप लोगों को इस बात की जानकारी होगी कि 2014 में जब हमारी गवर्नमेंट आई थी, उस समय एक्सपोर्ट जो भारत से होता था दुनिया के दूसरे देशों में, वह अप्रॉक्सीमेटली 600 करोड़ का होता था। आज हम वो अप्रॉक्सीमेटली 24,000 करोड़ तक ले गए हैं थोड़े ही समय में। हमारा टारगेट है कि 2029-2030 तक हम इसको 50,000 करोड़ तक ले जाएंगे। और मैं कहना चाहता हूं हमारा टारगेट ही नहीं है, बल्कि हम इस टारगेट को अचीव करेंगे। ये हमारा फर्म कन्विक्शन है। इंदिरा गांधी राष्ट्रीय कला केन्द्रे प्रधानमन्त्रिणः नरेन्द्र मोदिनः संस्कृतिम् आधृत्य प्रकाशितानां भाषणानां संकलनपरस्य पुस्तकस्य संस्कृतीत्याख्यस्य पञ्चमाध्यायस्य लोकार्पणकार्यक्रमः आयोजितः। तत्र कार्यक्रमे राज्यसभायाः उपसभापतिः हरिवंशः, इंदिरा गांधी राष्ट्रीय कला केन्द्रस्य अध्यक्षः राम बहादुर रायः, सचिवः डॉक्टर सच्चिदानंद जोशी अपि उपस्थिताः आसन्। कार्यक्रमं सम्बोधयन् जूना पीठाधीश्वरः आचार्य महामण्डलेश्वरः स्वाम्यवधेशानन्दगिरिवर्यः उक्तवान् यत् प्रधानमन्त्रिणः नरेन्द्र मोदिनः जीवने या चरित्रस्य उच्चता अस्ति, विचाराणां पवित्रता अस्ति अथ आचरणस्य पारदर्शिता अस्ति, तदीये मूले तदीयः आध्यात्मिकी शक्तिः एव अस्ति, यया सम्पूर्णे अपि विश्वे भारतं मानं वर्धितमस्ति इति उक्तवान् असौ। 2014 से लेकर आज तक के भारत में बड़े परिवर्तन हैं। वे पूरे विश्व का नेतृत्व करते हुए दिखाई दे रहे हैं। तो उसके मूल में उनके पास एक सांस्कृतिक बल है, आध्यात्मिक बल है। उनके पास जो चरित्र की उच्चता, विचारों की पवित्रता, आचरण की पारदर्शिता अथवा तो एक प्रखरता, बौद्धिकता, उनके पास एक अद्भुत एक उनका एक तेजो वलय जिसमें एक विराट पुरुष के दर्शन होते हैं, वह उनकी आध्यात्मिकता है। तो इस पुस्तक के माध्यम से ये दिखाई दे रहा है कि किस प्रकार से सांस्कृतिक नवोत्थान, किस प्रकार से एक वातावरण बनाए पूरे संसार में कि योग के द्वारा, आयुर्वेद के द्वारा, हमारे अन्य विचारों के द्वारा, उसके मूल में प्रधानमंत्री जी हैं। जैसे केन्द्रीय मंत्री अश्विनी वैष्णवः हरियाणा राज्यस्य मानेसर स्थले VVDN टेक्नोलॉजीज इत्येतस्य अन्तर्गतम् अत्याधुनिकं मैकेनिकल इनोवेशन पार्क इत्येतम् उद्यानम् उद्घाटितवान्। सममेव असौ VVDN इत्येतस्याः प्रयोगशालायाः निरीक्षणमपि कृतवान्। अत्रान्तरे केन्द्रीय मंत्री अश्विनी वैष्णवः उक्तवान् यत् नवाचारोद्यानस्य निर्माणेन भारतस्य इलेक्ट्रॉनिक्स इत्याख्यं विनिर्माणं संवर्धिष्यते।
केन्द्रप्रशासनेन विधिकमापविज्ञानसामान्यनियमस्य 11अधिक-2000 इत्येतस्य अन्तर्गतं वाहनानां गतिं मापनाय प्रयुज्यमानानां रडार इत्येतेषाम् उपकरणानां नियमाः अधिसूचितं कृताः सन्ति। उपभोक्तृकार्य खाद्य सार्वजनिक वितरण मन्त्रालयः उक्तवान् यत् राजमार्गसुरक्षा यातायात प्रवर्तने निष्पक्षतां वर्धनस्य उद्देश्येन एव इमे नियमाः जुलै मासस्य 1 दिनाङ्कात् प्रभाविनः स्युः। ऋतुविभागेन हिमाचलप्रदेशे प्रचण्डवृष्टिपातस्य उपलवृष्टेः च सञ्चेतना प्रकाशिता अस्ति। तत्रैव ऋतुविभागेन उत्तराखण्ड, गुजरात, दीव, दमन, दादरा, नगर हवेली इत्येतेभ्यः क्षेत्रेभ्यः अपि 7 दिनानि यावत् भीषणोष्णप्रकोपपरा सञ्चेतना प्रकाशिता अस्ति। श्रीमद्भगवद्गीतां भरतमुनिकृतं च नाट्यशास्त्रं यूनेस्को इत्येतस्य मेमरी ऑफ द वर्ल्ड रजिस्टर इत्येवं पञ्जिकायां सम्मिलिते, यत्र हि अनयोः ग्रन्थयोः पाण्डुलिपिरक्षणं निधित्वेन कर्तुं सम्मेलनम् अस्ति। एतस्मिन् सन्दर्भे प्रधानमन्त्री नरेन्द्र मोदी सामाजिके एक्स इति सञ्चारपटले प्रकाशनं कृत्वा प्रसन्नतां व्यक्तीकृतवान्। एतद्धि असौ सर्वस्मै भारतीयाय गर्वान्वितक्षणत्वेन प्रतिपादितवान्। प्रधानमन्त्री नरेन्द्र मोदी केन्द्रीय संस्कृति पर्यटन मन्त्रिणः गजेन्द्र सिंह शेखावतेन प्रकाशितं सन्दर्भं पुनः प्रकाशयन् लिखितवान् यत् विश्वस्मिन् विश्वे प्रत्येकं भारतीयाय एतत् गर्वपरं क्षणमस्ति। यूनेस्को इत्येतस्य मेमरी ऑफ द वर्ल्ड रजिस्टर इत्यत्र श्रीमद्भगवद्गीतायाः भरतमुनिकृतनाट्यशास्त्रस्य सम्मेलनम् अस्माकं शाश्वतबुद्धिमत्तायाः समृद्धसंस्कृतेश्च वैश्विकमान्यता अस्ति। श्रीमद्भगवद्गीता नाट्यशास्त्राभ्यां शताब्दकालेभ्यः सभ्यताचेतने संरक्षिते स्तः। तयोः अन्तर्दृष्टिः विश्वं प्रेरयन्ती अस्ति। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।